नमस्ते। अद्यतनपञ्चाङ्गं विश्वावसुसंवत्सरः दक्षिणायनं शरदृतुः तुलामासः शुक्लपक्षः दशमीतिथिः धनिष्ठानक्षत्रं शुक्रवासरः सूक्तिः विद्यार्थी लघुचित्तः स्यात्. A student should keep the mind light, that is open and humble. अद्यतनकथा आनन्दस्य अन्वेषणम्. प्रणवः इति कश्चन युवकः। सः सर्वदा सन्तोषेण भवितुम् इच्छति। सन्तोषेण भवितुम् आनन्देन भवितुं किं करणीयम् इति सर्वदा चिन्तयति। किमपि न स्फुरति। अन्यान् अपि पृच्छति। उत्तरं न प्राप्नोति। तथा एकदा स्वस्य मित्रं पृच्छति, अहम् आनन्देन भवितुम् इच्छामि, मया किं करणीयम् इति। तदा सः उक्तवान्, चिन्ता मास्तु, यावत् शक्यं तावत् धनम् अर्जयतु, धनं सम्पादयतु, धनेन आनन्दः भवति। ततः आरभ्य सः प्रणवः धनम् अर्जयितुम् आरब्धवान्। अधिकं धनम् अर्जितवान्। तस्य सम्पदपि महती अभवत्। तथापि तस्य आनन्दः किञ्चिदपि नास्ति। सः पुनः चिन्तयति, एतावता परिश्रमेण अहं धनम् अर्जितवान्, सम्पदं प्राप्तवान्, तथापि मम आनन्दः नास्ति इति सः चिन्ताकुलः अभवत्। सः पुनः मित्रं पृच्छति, भवता उक्तं मया कृतं, मम समीपे धनमस्ति, सम्पदस्ति, परन्तु आनन्दः नास्ति, मया किं करणीयम् इति। इदानीं सः मित्रम् उक्तवान्, चिन्ता मास्तु, भवान् विवाहं करोतु, पुत्राः भवन्तु, स्वबान्धवाः भवन्तु, तेन भवतः आनन्दः भवति इति। प्रणवः अपि तथैव कृतवान्। इदानीं तस्य पुत्राः अपि सन्ति, बान्धवाः अपि सन्ति, तथापि तस्य आनन्दः नास्ति। पुनः प्रणवः मित्रं पृच्छति, भवता उक्तं सर्वमपि कृतं मया, तथापि मम आनन्दः नास्ति, किं करणीयम् इदानीम् इति पृष्टवान्। इदानीं सुहृद् उक्तवान्, अस्तु, इतः परं किं करणीयम् इति अहमपि न जानामि। भवान् तत्र आश्रमे विद्यमानं गुरुं पृच्छतु, प्रायशः सः गुरुः जानीयात् इति। तथैव एषः प्रणवः अपि सर्वं धनं स्वीकृत्य सः गुरुः समीपं गतवान्। सः गुरुः एतं दृष्ट्वा, भवते किम् आवश्यकम् इति पृष्टवान्। एषः प्रणवः उक्तवान्, मम समीपे धनमस्ति, सम्पदस्ति, किन्तु आनन्दः नास्ति। आनन्दं कथमहं प्राप्नोमि इति भवान् एव सूचयतु। सः गुरुः एकक्षणं चिन्तयित्वा झटिति सर्वं धनं स्वीकृत्य धावितवान्। प्रणवः एतद् दृष्ट्वा, अहो, एषः गुरुः नास्ति। सः प्रणवः अपि तं गुरुं ग्रहीतुम् अनुधावितवान्। सः गुरुः सर्वत्र धावितवान्। धावित्वा धावित्वा अन्ते यत्र सः धावनम् आरब्धं कृतवान् तत्रैव स्थितवान्। पुनः प्रणवः अपि तत्र आगत्य स्थितवान्। इदानीं गुरुः धनं सर्वं प्रणवाय दत्तवान्। गुरुः पृष्टवान्, इदानीम् आनन्दम् अनुभवति वा इति। सः प्रणवः उक्तवान्, आम् आम्, इदानीम् आनन्दः अस्ति, कथम् इति गुरुं पृष्टवान्। गुरुः उक्तवान्, एतावत् पर्यन्तं भवतः मनः शान्तः न आसीत्। पूर्वमपि धनं कथञ्चित् सम्पादनीयम् इति चिन्तया भवतः मनः चञ्चलम् आसीत्। यदा अहं मया स्वीकृतं धनं भवते दत्तवान्, तदानीं भवतः मनः शान्तः अभवत्। तथा मनसि आनन्दः अपि जातः। आनन्दः अन्यत्र कुत्रापि नास्ति, अस्माकं मनसि एव आनन्दः अस्ति। मनः शान्तिः एव आनन्दाय कल्पते। मनश्शान्तिः एव आनन्दाय कल्पते इति सः गुरुः उक्तवान्। कथा अवगता वा? प्रश्नाः। युवकस्य नाम किम्?
युवकस्य नाम किम्? सः सर्वदा किं चिन्तयति? सः सर्वदा किं चिन्तयति? तस्य मित्रं प्रथमं किम् उक्तवान्? तस्य मित्रं प्रथमं किम् उक्तवान्? आनन्दं भवितुं किं करणीयम् इति मित्रम् उक्तवान्. आनन्दं भवितुं पुनः किं करणीयम् इति मित्रम् उक्तवान्. गुरुः किमर्थं धनं स्वीकृत्य धावितवान्? गुरुः किमर्थं धनं स्वीकृत्य धावितवान्? अन्ते गुरुः किम् उक्तवान्? अन्ते गुरुः किम् उक्तवान्? धन्यवादः.